श्रीगोमात्रष्टकम् वन्दे गोमातरं तां निखिलनुतनुतां सन्नुतां सन्नताङ्गीं भूते जीवातु भूतां त्रिभुवनविदितां भूतभर्त्रीं भवेशी वन्द्याङ्गीं वेदवन्द्यां विविधबुधविदैर्वेदविद्याविधानैः पायानो वेदमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो वेदमाता वितरतु नितराम् पुण्यकोटिस्वधाम्ना वन्दे गोमातरं तां वनजभवभवां भाविनीं बन्धुराणां पीयूषामोददुग्धां पुरहरशिरसन्नेत्रगौराङ्कभालाम् व्यञ्जत्सास्नाविशारैः अपकलितशिवाजानि सञ्जानुखेदां पायानो ज्ञानमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो ज्ञानमाता वितरतु नितराम् पुण्यकोटिस्वधाम्ना वन्दे गोमातरं तां विभुवनविसृजा भूमिभूत्यै प्रभूता लोकाशीर्भावबद्धा ऋषिततिरनया यज्ञगम्यं विजिये भूमिर्मातापि देव्या हितसकलगुणा सर्वसम्पद्विलेभे पाया नो देवमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो देवमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना वन्दे गोमातरं तां शिरसि परशिवं गोधिमूले च गौरीं नासायां कार्तिकेयं तदुभयपुटयोः कम्बलाश्वत्थकौ च मध्ये शृङ्गं च वैधं सरसिजनयनं धारयन्तीं च धर्मं पायानो लोकमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो लोकमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना वन्दे गोमातरं तां करनिकरदिवाकारराकेन्दुनेत्रां जीवज्वालावलीढा परिवृढदृढवाहानुसंयुक्तदन्तां राजद्रोमाविराजीं रजनिचररुचारुच्यसन्धामलोमा पायानो लोकमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो लोकमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना वन्दे गोमातरं ताम् तु हि न तनुभवाह संवाह देहा वेलद्विचीवितानत्रिजटवरजटाक्लेदभागीरथिकां भ्राजत्तुङ्गोत्तमाङ्गे कलितवसति फालाग्निसम्पुल्लगात्रां पाया नो वन्द्यमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पाया नो वन्द्यमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना वन्दे गोमातरं तां धृतितिमिरहरा नूकसङ्क्लेशनाशां क्षौणि प्राचीरसम्पद्विलभनमथने कामधेनुस्वरूपां ब्रह्मेन्द्रोपेन्द्रवन्द्यां विधिसुतशबला आत पायानो राष्ट्रमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना पायानो राष्ट्रमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना वन्दे गोमातरं ताम् कृषिऋषिविभवां विश्वसद्धर्मगोप्त्रीं ध्यातौ वेति प्रतिताम् अरिततिविमुखैः वातपर्णाशनैश्च रस्यै सुग्रासपानैः रमति वै पायानो विश्वमाता वितरतु नितरां पुण्यकोटिस्वधांना पायानो विश्वमाता वितरतु नितरां पुण्यकोटिस्वधां पायानो विश्वमाता वितरतु नितरां पुण्यकोटिस्वधाम्ना इति श्रीगोमात्रष्टकस्तोत्रं सम्पूर्णम्